श्रीराम। आज पवित्र सुंदरकांड पाठरे आपण मानक अनेक अनेक स्वागत। यही वीडियोटी जदि आपण को भल लगे तेबे दयाकोरी चैनल को सब्सक्राइब करंतु एवं बेल आइकन को दबाई दियंतु। कमेंट रे निश्चय लिखंतु आपण केउठु देखुचंती एवं जय श्रीराम लिखि आपण को भक्ति देखांतु। चलतु भगवान हनुमान कृपारे आरंभ करिबा सुंदरकांड पाठर। ओम श्री गणेशाय नमः। जय श्रीराम। सुंदरकांड तृतीय सर्ग। श्रीमद् वाल्मीकि रामायणे सुंदरकांडम् अथ तृतीय सर्गः। सांलवशिखरे लवें लम्बोदयदशग्नीभे सत्त्वमस्ताय मेधावी हनुमन्मरुतात्मजः विशिलङ्कामहासत्त्वा विवेश कपिकुञ्जरः रम्यकाननतोयाढ्यं पुरीं रावणपालितां शारदां बुधर प्रख्यर्भव निरूपशोभितां सागरकमणिघोषां सागरानिलसेवितां सुपुष्टबलसंपुष्टां यथैव विटपावतीं चारुतोरणयः पाण्डुरद्वार तोरणम् भुजगाचरितं गुप्तं शुभं भोगभतिमिव तांस विद्वद्घनाकीर्णा ज्योतिर्मगने सेवितं मन्दमारुतं संचारं यथेन्द्रस्यामरावतीं शान्तं कुभेन्महात्मा प्राकारेणाभिसवृतं किङ्किणीजालघोषाभिः पताकाभिरलं कृताम् आसाद्य सहसा हृष्ट प्राकारमभिपेदिवान् विस्मयाविष्टहृदय पुरीमालोक्य सर्वतः जाम्बूनदमर्ये द्वारे वैडूर्यकृतवेदिके वज्रस्फटिकमुक्ताभिः मणिकुटिमभूषितेः तप्तहाटकन्युजोहे राजतामलपण्डुरेः वज्रोयकृतसोपाने स्फटिकन्दरपांशुभिः चारुसंजवनपतेः हमीवत्पतितोः शुभेः प्रचण्डहीनं सङ्घुष्टे राजहंसनिसेवितेः तुर्यभरणनिघोषे सर्वत्र प्रतिनदितां वशोकसारप्रतिमां तां वीक्ष्य नगरीं ततः हमिवत्पतितुं कामां जहर्षः हनुमान् कपिः तासामीख्यं पुरीं रम्या रक्षासाधिपते शुभां
अनुतममृधियुतं चिन्तयामास वीर्यवान् नियमनेन नगरी शक्या धर्षयितुं बलाढ्यो रक्षिता रावण बलेन्निरुद्यतायुधधारिभिः कुमुदङ्गदयवापी सुषेणस्य महाकपेः प्रसिद्धेय भवे भूमि मे दैदिगिदयोरपिः विवस्वतस्तनुजश्च हरेश्च कुशपर्वणः राक्षसकेतुमालस्य मम चैव गतिर्भवेत् समीक्षतु महाबाहु राघवस्य पराक्रमम् लक्ष्मणस्य च विक्रातमभवत् प्रीतिमान् कपिः ताङ्गतपसनपेतं पुष्टागारवतं सकां यन्त्रागारस्तनिमृदं प्रमदामि बभूषितां तानस्ततिमिरं दीप्तेर्भा स्वरश्च महागृहे नगरीं राक्षसेन्द्रस्य स ददर्श महाकपिः थसा हरिशार्दूलं प्रविशन्तमहाबलं नगरीश्वेन रूपेण ददर्श कवत्मतजम् सातं हरिवरं दृष्ट्वा लङ्का रावणपरीताः स्वयमवतिथा तत्र विकृतननादर्शना पुरस्तात्तपि वर्जस्य वायुसुनरतिष्ठत मुञ्चमानमहानादमात्र पवनात्मज कथञ्चन च कायेन इह प्राप्तो वनालय कथय स्वह्ययतन्त यावत् प्राणधारणिन्दे न शक्यं लङ्का प्रवेष्टुं वानरसुवा रक्षिता रावण बैलरविगुप्ता समं ततः अततामरविद्वर हनुमन् ग्रतहस्तितं कथयिष्यामि ते तत्त्वं यनं तु परिपृच्छसि कातुं विरूपनयना पुरद्वारे वतिष्ठसि किमर्थचापिं मारुद्वा निर्भश्चयसि दारुणा हनुमन्द्वचन श्रुत्वा लङ्का सकामरूपिणी उवाचं वचनं क्रुधा परुषं पवनात्मज अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञा प्रतीक्षा दुर्धसा रक्षामि नगरीमिमां न
न शक्यमवज्ञाय प्रवेष्टुनगरित्वा अद्य प्राणे परित्यक्ता स्वप्यसे निहतो मया अहं विनगरीं लङ्का स्वयमेव प्रभगम् सर्वतः परिरक्ष्यामि यत् ते कथितं मया लङ्काया वचनं श्रुत्वा हनुमन्मारुत्मात्मजः जज्ञवान् हरिश्रेष्ठ स्थितस्नेहैवापरः सतं स्त्रीरूपविकृतं दृष्टो भवानरपुङ्गवः अभवासेथ मेधावी सत्त्ववान् प्लवगर्षभः रक्ष्यामि नगरीं लङ्का शाटप्रकारतोरणं निर्विशकमिमलोकं पश्यन्त्यस्तव सम्प्रतम् इत्यर्थमिह सप्ताप्तः परं कौतूहलं हि मे वनन्योपवनानिह लङ्काया काननानि च सर्वत्र गृहमुख्यानि द्रष्टुमागमनं हि मे तस्य तत्त्वं च श्रुतं लङ्का सकामरूपिणी भूय एव पुनर्वाक्यं बभासे पुरुषाक्षरं मामनिर्जित्य दुर्बुधे राक्षसेश्वरपालिताम् न शक्यमद्य ते द्रष्टुं पुरीं वानराधम ततः स कपिशादुल्लस्तमुवाच निशाचरीं दृष्ट्वा पुरीमिमभद्रे पुनः यशो यथा गतम् ततः कृत्वा महानादं सा विलङ्का भयावहं कालेन वानरश्रेष्ठं घातयामास वेगिता ततः स कपिशार्दूल लङ्कायातातीतो वृषम् ननाद सुमहानादं वीर्यवान् पवत्नामज ततः सर्वटङ्यामास वामहस्तस्य सङ्गुलिः मुष्टिनाभिजघनेनं हनुमान् क्रोधमूर्छितः श्रीचेति मन्यमानेन नातिक्रोध स्वयं कृतः सा तु तेन प्रहारेण विहोलङ्गिनी साचरी पपडसहसा भूमौ विकृतननदर्शनः ततस्तु हनुमान् प्रज्ञस्ता दृष्ट्वा विनिपातिताम् रूपञ्चकार तेजस्वी मन्यमानः स्त्रियं तु दूतं ततो विभूषन् सविघ्ना लङ्का सगद्गदाक्षर उवाच गर्वितं वाक्यं
हनुमन्तप्लवङ्गमं प्रसीद सुमहाबाहो प्रायुष हरिषतमा समये सौम्य तिष्ठन्ति सत्वं बत महाबलाः अहन्तु नगरी लङ्का स्वयमेव प्लवङ्गम् निर्जिताहं त्वा वीर विक्रमेण महाबलः इन्धन्तु तथ्यं शृणु वे ब्रुवन्त्य मे हरीश्वर स्वयं भुवापुरदत्तं वरदानं यथा मम यदा त्वं वानर कश्चिद्रिकमान्दसमानये तदा त्वया हि विज्ञेयं रक्षसंभयमागतम् स हि मे समः सौम्य प्राप्तोऽद्य तव दर्शनात् स्वयं गुविहित सत्येन तस्यास्ति व्यतिक्रमः सीतानिमित्तं राज्ञस्तु रावणस्य दुरात्मनः राक्षसा चैव सर्वेषां विनाशसमुपागतः तप्तो विश्वहरिश्रेष्ठ पुरीं रावणपालिताम् विध्वंस्य सर्वकार्याणि यानि यानि वाञ्छसि प्रविश्य शापप्रहन्ता हरीश्वरशुभं पुरी राक्षसमुख्यपालितं यदृच्छयातुं जनात्मजां सतीं विमाग्र सर्वतोरथ गतयता सुखम् इत्यस्य श्रीमद् रामायणे वाल्मीकीय आदिकाव्ये सुन्दरकाण्डे 3य सर्गः। जय श्री राम।